Vanakkam students, now we are going to discuss lesson 1's question and answers. First question. Vaidyena prathamam kim jnatavyam? Vaidyena prathamam kim jnatavyam? Paratattvam, swatattvam, rogatattvam. Yes, correct answer is rogatattvam. उपकारः कस्मात् अपि महत् स्यात्. उपकारः कस्मात् अपि महत् स्यात्. स्वर्गादपि, धनादपि, भुवनादपि. Yes, correct answer is भुवनादपि. सुब्रह्मण्य भारतेः जन्मस्थानं किम्? सुब्रह्मण्य भारतेः जन्मस्थानं किम्? चेन्नै, एट्टयपुरम, कुंभकोणम. Yes, correct answer is एट्टयपुरम. Next, कः श्रेष्ठः ग्रन्थः अस्ति? कः श्रेष्ठः ग्रन्थः अस्ति? वेदः, साहित्यम, अलंकारः. Yes, correct answer is वेदः. कः भुवि महीयते? कः भुवि महीयते? उपकार विस्मर्ता, अपकार स्मर्ता, अपकार विस्मर्ता. Yes, correct answer is उपकार विस्मर्ता. भूलोके श्रेष्ठतमः देशः कः? भूलोके श्रेष्ठतमः देशः अमेरिका, आफ्रिका, भारतम. Yes, correct answer is भारतम. सर्वदा कः सोढव्यः? सर्वदा कः सोढव्यः? अपकारः, उपकारः, परोपकारः. Yes, correct answer is अपकारः. पक्षिणः कं त्यजन्ति? पक्षिणः कं त्यजन्ति? शुष्कतटाकम्, उष्णतटाकम्, शीततटाकम्. Yes, correct answer is शुष्कतटाकम्. के खेदेपि सह स्युः? के खेदेपि सह स्युः? शत्रवः, राजानः, बान्धवाः. Yes, correct answer is बान्धवाः. कार्यसाधक उपायः कति? कार्यसाधकः उपायः कति? एकं, पञ्च, द्वे. Yes, correct answer is पञ्च. तिरुक्कुरल् ग्रन्थे कति भागाः सन्ति? तिरुक्कुरल् ग्रन्थे कति भागाः सन्ति? त्रयः, चत्वारः, सप्त. Yes, correct answer is त्रयः. श्रेष्ठा नदीषु का प्रथमा? श्रेष्ठा नदीषु का प्रथमा? कावेरी, ताम्रपर्णी, गंगा. Yes, correct answer is गंगा. मूदुरै ग्रन्थस्य रचयिता का? मूदुरै ग्रन्थस्य रचयिता का? सरस्वती, औवैयार्, विजया. Yes, correct answer is औवैयार्.